पशोगुश्च मह्यमावह जीवनं च दिशो दश। दीपाराधन मुहूर्त शुभ मुहूर्त अस्तु। ओम उद्देप्य स्वजातवेदो भग्नन्निर्वृतिं मम पशोगुश्च मह्यमावह जीवनं च दिशो दश। दीपाराधन मुहूर्त शुभ मुहूर्त अस्तु। सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्तानुकूल्यता फलसिद्धिरस्तु। दीपराजदेवताभ्यो नमः। एते गन्धाक्षतपुष्पधूपदीपोत्तरीयाभरणाद्यलङ्काराः सर्वोपचारान् समर्पयामि। ओम उद्देप्य स्वजातवेदो भग्नन्निर्वृतिं मम पशोगुश्च मह्यमावह जीवनं च दिशो दश। दीपाराधन मुहूर्त शुभ मुहूर्त अस्तु। कुङ्कुमादिपरिमलद्रव्याणि समर्पयामि। हरिद्राचूर्णं समर्पयामि। पुष्पाणि समर्पयामि। एते गन्धाक्षतपुष्पधूपदीपोत्तरीयाभरणाद्यलङ्काराः सर्वोपचाराः। अयं मुहूर्त शुभ मुहूर्त अस्तु। ओम नमः सदसे नमः सदसस्पतये नमः सखीनां पुरोगाणां चक्षुषे नमो दिवे नमः पृथिव्ये सप्रदभां मे गोपाय एतदभ्याः सभासदा तामिन्द्रियावतः कुरु सर्वमायुरुपासदा। सर्वेभ्यो विविष्टेभ्यो ब्राह्मणेभ्यो नमो नमः। सर्वेभ्य श्री वैष्णवेभ्यो महाभागवतेभ्यो नमः इति नमस्कारं कुर्यात्। अशेषे हे परिषद आचम्या हस्तं प्रक्षाल्य अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः। अच्युतानंद गोविंद नामोच्चारण वेददेः नश्यन्ति सकलान् रोगान् सत्यं सत्यं वदाम्यहम्। शुभाभ्यदयार्जं च शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यान्यम्बो द्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणे दिग्भागे श्रीरङ्गस्योत्तरदिक्प्रदेशे कृष्णा गोदावर्योर्मध्यप्रदेशे भगवद्भागवताचार्य सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री प्रभवादि संवत्सराणां मध्ये स्वस्ति श्री विश्वावसो नाम संवत्सरे श्री उत्तरायणे वसन्त ऋतौ वैशाखमासे शुक्लपक्षे अद्य पौर्णम्यां शुभतिथौ वासरः वासरस्तु इन्दुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषण विशिष्टायामस्यां शुभतिथौ अस्य श्रीभगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलयावतीर्णस्य श्रीभूनीला समेत श्री वेङ्कटेश्वर स्वामिनः कृपया एवं श्री विजयवल्ली समेत श्री सुदर्शन लक्ष्मी नारसिंहस्वामिनः एवं श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्री कोदण्ड रामचंद्र स्वामिनः एवं श्री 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 त्रिदण्डि भगवद् रामानुजाचार्य स्वामिनः कृपया एवं श्री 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 त्रिदण्डि श्रीमन्नारायण रामानुजचनजीयर् स्वामिनः श्रीचरणानां मङ्गलाशासनपूर्वकं यजमानस्य समस्तमङ्गलावाप्यर्थं सङ्कल्पित अस्य भक्तस्य यजमानस्य गोत्रोद्भवस्य नामधेयस्य वल्लुट्ल गोत्रोद्भवस्य वेंकट सत्यनारायण चौधरी नामधेयस्य धर्मपत्नी गीता चौधरी नाम्नी पुत्रिकस्य युक्ता चौधरी नाम्नी एकता चौधरी नाम्नी यजमानस्य मातुः रत्नकुमारी नाम्नी नूतन व्यापार संस्थायां न्यू टैलेंट रोर्स नामधेयस्य व्यापार संस्थायां दिनदिनाभिवृद्धि सिद्ध्यर्थं चलनचित्र नूतन संस्थायां व्यापार दिनदिनाभिवृद्धि सिद्ध्यर्थम् अस्माकं सह कुटुम्बानां सह बान्धवानां च रेचर्ल गोत्रोद्भवस्य नंदमूरि तारक रामाराव नामधेयस्य कथानायकस्य नामधेयस्य नंदमूरि तारक रामाराव नामधेयस्य सह कुटुंबानां सह बान्धवानां च చెప్పేటువంటి సంకల్పాన్ని చెప్పండమ్మా. अस्माकं मम सह कुटुंबानां सह बान्धवानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य धन धान्य पुत्र पौत्र अभिवृद्धि सिद्ध्यर्थं धर्म। अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम आध्यात्मिक आदिदैविक आदिदैविक आदिभौतिक तापत्रय निवारण अर्थम मनः अभिलषित कामना सिद्ध्यर्थम मम व्यापारेषु उद्योगेषु व्यवहारेषु सकलकार्येषु दिग्विजयता दिग्विजयता प्राप्यर्थम अप्राप्य लक्ष्मी प्राप्यर्थम प्राप्य लक्ष्मी स्थिरनिवास सिद्ध्यर्थम मम नूतन चलनचित्र दिग्विजयता प्राप्यर्थम प्रारंभ सुमुहूर्त सिद्ध्यर्थम प्रारंभ समये ये ग्रहाः अरिष्ट स्थानेषु शुभस्थान फलसिद्ध्यर्थम मम नूतन व्यापार संस्था दिन दिन अभिवृद्धि सिद्ध्यर्थम सकल सन्मंगला अवाप्ति अर्थम नूतन चलनचित्र प्रारंभ महोत्सव आराधना अंगम भगवत भागवत आचार्य कृपा कटाक्ष फल सिद्ध्यर्थम विश्वक्सेन सहित महा गणाधिपति पूजाख्यम आचार्य श्रीहस्तेन कारयिष्ये। तदादौ शुद्ध्यर्थं वृद्ध्यर्थम् अभ्युदयार्थं च येभिः श्रीवैष्णवैर्महाजनैः सह भगवद्वासुदेव पुण्याहवाचनं करिष्ये तदङ्ग निर्विघ्नेन परिसमाप्यर्थं विश्वक्सेनाराधनं च करिष्ये तदङ्ग पात्रासाधनं च करिष्ये महागणाधिपति आराधनं च करिष्ये इति सङ्कल्प्य ॐ मम आग्ने वर्चो विहवेश्वस्तु वयं द्वेन्दानास्तनुवं वृषेम मह्यन्नमन्तां प्रतिस्रत्वयाध्यक्षेण पृतनाजयेम गङ्गे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धु कावेरि जलेऽस्मिन् सन्निधिं कुरु। ॐ आपो वा इदगुं सर्वं विश्वभूतान्यापः प्राणावापः पदवापोन्नमापो मृतमापः सम्राडापो विराडापः स्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो यजोगुष्यापः सत्यमापः सर्वा देवतापो भूर्भुवः सुवराप। ॐ अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं समाह्याभ्यन्तरश्रुतिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। आवाहयामि ततः महागणाधिपति ध्यानं कुर्यात्। ॐ श्रीमान् सूत्रवदेनादो गजाश्वमुखसेवितः प्रसन्नवदनः शान्तप्रभाकर समप्रभो वेत्रपाणि ऋषिकेशो विश्वरक्षापरायणः भक्तान्तराय विद्वंसी आर्यामात्यः कृतानपि। ॐ शमुचेनान्यवेत् परितो मदन्ते स विश्वक्सेनान्नयं धियोऽस्मान् देस्त्रियं च वयं जुष्मः स विश्वक्सेनाभिवृजिराहवे पुरुषाय विद्महे वेत्रहस्ताय धीमहि शान्तः प्रचोदयात्। ॐ गणानां त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतभिः सेदसादनः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात्। ॐ भूः महागणाधिपतिमावाहयामि। भुवः महागणाधिपतिमावाहयामि। ॐ सुवः महागणाधिपतिमावाहयामि। ॐ भूर्भुवः स्वः महागणाधिपतिमावाहयामि। आवाहितदेवताभ्यो नमः। ध्यानपूर्वक नमस्कारानि समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। पादयोः वाद्यं समर्पयामि। तिरुमुखमण्डले आचमनीयं समर्पयामि। औपचारिकेण स्नानं समर्पयामि। स्नानान्तरं शुद्ध आचमनीयं समर्पयामि। वस्त्रार्थमुपवीतार्थमक्षतानि समर्पयामि। कुङ्कुमादिपरिमलद्रव्याणि समर्पयामि। हरिद्राचूर्णं समर्पयामि। ॐ गन्धद्वारान् दुरादर्शान् नित्यपुष्टां करीषिणी ईश्वरें सर्वभूतानां तामिह पक्वये श्रियम्। सुमङ्गले देवेरियं वधूरिमागो समेत पश्यता सौभाग्यमस्यै दत्त्वा याधास्तं विपरेतन विविध परिमल पत्र पुष्पाञ्जलिं समर्पयामि धूपमाघ्रापयामि पुष्पैः पूजयामि। ॐ श्रीमते नमः। ॐ सूत्रवत्या समेताय ॐ श्रीमते नमः। महागणाधिपतये नमः। ॐ सूत्रवत्या समेताय नमः। महागणाधिपतये नमः। ॐ शैनेशाय नमः। महागणाधिपतये नमः। ॐ सर्वपालकाय नमः। महागणाधिपतये नमः। ॐ शोभनांगाय नमः। महागणाधिपतये नमः। ॐ मणिकुण्डलधराय नमः। महागणाधिपतये नमः। ॐ तप्तकाञ्चन भूषणाय नमः। महागणाधिपतये नमः। ॐ करिवक्त्राय नमः। महागणाधिपतये नमः। ॐ हरिप्रियाय नमः। महागणाधिपतये नमः। ॐ सर्वशास्त्रार्थतत्त्वज्ञाय नमः। महागणाधिपतये नमः। ॐ सर्वाभीष्टफलप्रदाय नमः। श्रीमन्महागणाधिपतये नमो नमः। नानाविध परिमलपत्र पुष्पाञ्जलिं समर्पयामि धूपमाघ्रापयामि। ॐ मूर्धानं दिवाहरतिं पृथिव्यामि ईश्वानरमृताय दहतमग्न्यौ कविगो सम्राजमतिथिञ्जनानामासन्नापात्रं जनयन्त देवाः साक्षात् दीपं दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। यथा भागतः अत्रोपस्थित गुडनैवेद्यं समर्पयामि। प्रोक्ष्य परिशिच्य ओम या फलिनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदास्तानामुञ्चन्त्वगुंवसः। ओम या फलिनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदास्तानामुञ्चन्त्वगुंवसः। ततः प्रोक्ष्य परिशिच्य शोषणदाहन प्लावनादिभिर्विशोध्य सुरभिमुद्रयामृते कृत्य ॐ देवस्य त्वा सवितप्रसवे अश्विनोर्बाहुभ्यां पूष्णहस्ताभ्याम् आददे मध्ये मध्ये पानीयं समर्पयामि। भोजनं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। ताम्बूलं समर्पयामि। सुवर्णमन्त्र पुष्पदक्षिणाञ्जलिं समर्पयामि। ॐ अतो देवा वन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः। मङ्गलनीराजनदीपं सन्दर्शयामि। ॐ मानोहिगुंसेज्जातवेदो कामस्वं पुरुषं जगतो अभिप्रदघ्नागहि श्रिया परिपातया सम्राजं च विराजं चाभिश्रेर्याजनो गृहे लक्ष्मीराष्ट्रश्रियामुकेतयामासगो श्रुतामसे। जय बोल महागणाधिपति भगवान के जय। जय बोल विश्वक्सेन भगवान के जय। अनया ध्यानावाहनादि षोडशोपचार पूजया आवाहित विश्वक्सेन सुप्रीत सुप्रसन्नाः वरदा भवन्तु। महागणाधिपति देवता सुप्रीताः सुप्रसन्नाः वरदा भवन्तु। उत्तरे शुभकर्मण्य विघ्नमस्त्वित्यनुगृह्णन्तु भवन्तः। उत्तरे शुभकर्मण्य विघ्नमस्तु। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानस्तजन्ते यत्र पूर्वे साध्याः सन्ति देवाः शोभनार्थे क्षेमाय पुनरागमनाय च। विश्वक्सेन प्रसादं भगवत पादमूले समर्प्य श्रीनिवास स्वामी पादमूले समर्प्य व्यस्तहस्त प्रणमेत्। नवो नवो भवति जायमानान्नां केतुरसदामेष्यग्रे भागं देवेभ्यो विदधास्यायं प्रचन्द्रमा स्थिरति दीर्घमायुः। अनयोः विश्वक्सेनानुग्रह प्रसाद सिद्ध्यर्थेन यजमानस्य संकल्पित नूतन चलनचित्र संस्थायां व्यापार दिन दिनाभिवृद्धि सिद्ध्यर्थेन विश्वक्सेनानुग्रह प्रसाद फल सिद्धिरस्तु। ततः शुद्धिपुण्याह वाचनं करिष्ये। ॐ सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नश्चक्र प्रचोदयात्। ॐ ॐ ॐ परमधामावस्थितमदनुग्रह काम्यया उच्यतावतारेह मन्त्रसिद्धिर शरीर। ॐ नमो नमः भगवन् सुदर्शन आगच्छ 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 स्वाहा। एवं इमं मे वर्णश्रुतिहवमध्याजमृतयामस्युराजगे तत्त्वायामि ब्रह्मणा वन्दमानस्तदा चास्ते यजमानो हविर्मानो वरुणे हवोद्यर्जगं समानाय प्रमोषेः यच्छिद्यते विशो यथा प्रदेव वरुणव्रतं मिनीमसिद्यविद्यवे यत्किञ्चेदं वरुणदेव्येजने विद्रोहं मनुष्याच्चरामते। अतिथे यत्तव धर्माय देवरेरितः स्वामिनः मनस्समाधि यदा प्रसेदन्तु भवन्तः भवद्भिरनुज्ञात पुण्याहं वाचयिष्ये भगवतो बलेन भगवतस्तेजसा भगवतः कर्म करिष्यामि स्वस्वदीयान्यस्वरूपस्थिति प्रवृत्ति स्वशेषते करसेनानेनात्मना स्वार्थस्वकर्तृभावेन स्वकीय कल्याणतमा अखिल परिजन परिच्छदान्वितं स्वात्मानं स्वयमेव प्रीतं कारयितुमुपक्रमते भगवान् पवित्र वासरेव पवित्र तत्पादोदकं पवित्रम पुण्याहं भवन्तो ब्रुवन्तो ततः यजमानस्य पूर्वोच्चरिदेवगुणविशेषणविशिष्टायामस्यां शुभतिथौ यजमानस्य नूतन चलनचित्र व्यापार संस्थायां प्रारंभ दिवसेन व्यापार संस्थायां दिनदिनाभिवृद्धि सिद्ध्यर्थम नूतन चलनचित्र दिग्विजयता प्राप्ति सिद्ध्यर्थम कर्मणः ऋद्धिं भवन्तो ब्रुवन्तो कर्मरुध्यतां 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 ऋद्ध्यात्महव्यैर्नमसो पदत्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधा निमिषा वर्धयन्तः जीवेम शरदस्य वीराः इदं पूर्वसङ्कल्पित प्रकारेण नूतन व्यापार संस्थायां दिनदिनाभिवृद्धि सिद्ध्यर्थं यजमानस्य सङ्कल्पित नूतन चलनचित्र दिग्विजयता प्राप्ति सिद्ध्यर्थं स्वस्ति भवन्तो ब्रुवन्तो कर्मणे स्वस्ते कर्मणे स्वस्ते कर्मणे स्वस्ते स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ओम शांति शांति शांतिः। ओम एकपदे द्विपदे त्रिपदे चतुष्पद्यस्य पदतेन निबध्यते। नमस्ते तुरीयाय दर्शिताय पदाय परोरुदे सावदो मा प्रावदो। एतदा परा प्रकृतिः एतत् परं ब्रह्म एतत् परमात्मा सर्वविदः सर्वज्ञः सर्वेश्वरः सर्वदर्शी समुद्धिर्वदे स्वात्मा समाराधयन् अन्योनादिरनन्दः दुर्वयक्रोधः निर्दोषः निर्वदिष्टः भगवान् दीर्घायुरस्तु भगवान् वासुदेव करोति अक्षते रक्षतं चास्तु कुशलं भगवान् वासुदेव करोति सुमनसः सौमनस्य वस्तु भगवान् वासुदेव करोति भगवान् वासुदेव संघर्षण प्रद्युम्न निरुद्ध पुरुष सत्य अच्युत अनंतो वर्धत भगवान् वासुदेव संघर्षण प्रद्युम्न अनिरुद्ध पुरुष सत्य अच्युत प्रीयता भगवान् वासुदेव संघर्षण प्रद्युम्न निरुद्ध पुरुष सत्य अच्युत अनंत शांतिरस्तु शुद्धि मंत्राणि वाचयेत् शुद्धयेस्तु परो देवो वासुदेवोस्तु शुद्धये शुद्धयेस्तु प्रद्युम्नश्चास्ति शुद्धये इत्थमेकायनं प्रोक्तुं पुण्याहं दीक्षितोत्तमैः तद्विश्वमात्मानं प्रोक्षयेत् पुनः। ॐ पृथिवे शान्ता शाग्निना शान्ता सामे शान्ता सुजगो समयत अन्तरिक्षगो शान्तं तद्वायुना शान्तं तन्मे शान्तगो सुजगो समयत शान्ता साधित्येन शान्ता सामे शान्ता सुजगो समयत पृथिवी शान्तिरन्तरिक्षगो शान्तिर्द्योः शान्तिर्दिशः शान्तिरवान्तरदिश शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिर्पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः। त्वया गो शान्त्या सर्वशान्त्यामख्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः। सहना भवतु सह वीर्यं करवावहै तस्मिनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। साधकहस्तान् दर्भान् गृहीत्वा तान् करकोपरिविन्यस्य साक्षरमर्घ्यपात्रं करकवामपार्श्वे विन्यस्य करकजलम् अर्घ्यजले सिञ्चन्। ॐ अथ शान्तिरस्तु तुष्टिरस्तु पुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्य समृद्धिरस्तु ऐशान्यां बहिर्देशे अरिष्ट निरसनमस्तु आग्नेयाय यत्पापं तत्प्रतिहतमस्तु सर्वाः सम्पदस्तु सर्वशोभनमस्तु यजमानस्य संकल्पित नूतन व्यापार दिनदिनाभिवृद्धिरस्तु तथास्तु यजमानस्य संकल्पित नूतन चलनचित्रं दिग्विजयता वाप्तिरस्तु तथास्तु सर्वाः सम्पदस्तु सर्वशोभनमस्तु। ॐ शतधार सहस्रधारमपरिमितधारमच्छिद्रमक्षय्यमनन्तं परमं भवे सहस्रधारमपरिमितधारमच्छिद्रमनन्तमक्षय्यं। परमं पवित्रं भगवान् वासुदेव पुनातो स्थानानि तेजानि सहस्रबाहो वरेण्यनामा विरदांसि नाम तेभ्यो नमस्ते मधुसूदनाय तत्राभिमानं परिरक्षयन्तव प्राच्यां दिश देवो वासुदेवो मार्जयता दक्षिणस्यां दिशि देवो सङ्कर्षणो ऊर्ध्वायां दिशि देवो यज्ञः संवत्सरो गदाधरो महापुरुषो मार्जयतात्। ओम येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तुम प्राजापत्यो पवित्रो शतोऽध्यामको हिरण्मयमो तेन ब्रह्मविदो वयो भूतं ब्रह्म पुनेमहे सुनीते सहमा सोमस्तस्यावरुणः समीक्ष्या यमो राजा प्रवृणामि पुनातु जातवेदा मूर्जयन्त्या पुनातु। చెప్పండి. इति एतेभ्यः श्रीवैष्णवेभ्यः नाना गोत्रेभ्यः नाना नामभ्यः स्वस्ति वासुदेव पुण्याः वाचन मंत्र जप दक्षिणाः मम यजमानस्य मनसि उत्साहः अपरिमित हिरण्यं तुभ्यमहं संप्रदते न मम ततः स्त्रमन्त्रं सर्वसंभाराधींश्च प्रोक्षयेत्। ॐ अथ महागणाधिपति ध्यानं कुर्यात्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मोषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकरो रक्तवासजं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्टाद्यौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। ॐ नमो व्रातपतये नमो गणपतये नमः प्रबलपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवदूताय श्रीवरदमूर्तये नमो नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। महागणाधिपति ध्यानं समर्पयामि आवाहयामि। ततः दुर्गाध्यानं समर्पयामि। ॐ जातवेदसे शृणुवाम सोममराते यदा निदहाति वेदः स नः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तमसाज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवे गोशरणमहं प्रपद्ये सुतरसे नमः। कात्यायनाय विद्महे कन्याकुमारि धीमहि తన్నో దుర్గ ప్రచోదయాత్. అమ్మవారిని ధ్యానం చేసుకొని అక్కడ పుష్పాలను సమర్పించండి. అక్కడికి ఓం నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్ర్యంబకాయ త్రిపురాంతకాయ త్రికాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః. పార్వతీ పరమేశ్వరమావాహయామి. సపీతవస్త్రం సరసీరుహే క్షణం సహారవక్షస్థలశోభికౌస్తుభం నమామి విష్ణుం శిరసా చతుర్భుజం వినా వెంకటేశం ననాథో ననాథ సదా వెంకటేశం స్మరామి స్మరామి. హరే వెంకటేశ ప్రసేద ప్రసేద ప్రియం వెంకటేశ ప్రయచ్చ ప్రయచ్చ. అజ్ఞానినా మయా దోషాన్ శేషాన్ విహితాన్ హరే. క్షమస్వత్వం క్షమస్వత్వం శేషశైల శిఖామణే. శ్రీ అలర్మేల్ మంగా పద్మావతి గోదా సమేత శ్రీ కలియుగ ప్రత్యక్ష దైవ శ్రీ శ్రీనివాస స్వామి దివ్య పరబ్రహ్మణే నమః. ధ్యానం సమర్పయామి ఆవాహయామి. మహాలక్ష్మి ఓం భగవన్నారాయణాభిమదానురూపస్వరూపరూప గుణవిభవైశ్వర్య శీలాద్యనవధికాతిశయ అసంగేయ కళ్యాణ గుణగణ పద్మవనాలయ భగవతే శ్రియం దేవీం నిత్యానపాయినీం నిరవధ్యా దేవదేవ దివ్య మహిషే అఖిల జగన్మాతరం అస్మన్మాతరం శరణ్య శరణ్య అనన్య శరణః శరణమహం ప్రపద్యే. ధ్యానం సమర్పయామి మహాలక్ష్మీ దేవతాభ్యో నమః. ఆవాహయామి రమా సహిత సత్యనారాయణ స్వామి వరబ్రహ్మణే నమః. శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాకారం గగన సదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగిరుత్యానగమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథం. రమా సహిత వీరవేంకట సత్యనారాయణ స్వామినే నమో నమః. ఆవాహయామి ఆవాహిత దేవతాభ్యో నమః. ప్రణామ. సరస్వతి నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా. తదః జ్ఞానానందమయం దేవం నిర్మలస్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవముపాస్మహే. వ్యాఖ్యాముద్రాంకర సరసిజైః పుస్తకం శంఖచక్రే బిభ్రద్భిన్న స్ఫటికరుచిరే పుండరీకే నిషన్నః అమ్లానశ్రీరమృత విశదైరంశుభిప్లావయన్మా ఆవిర్భూయాదనఘమహిమా మనసే వాగదీశ. తదః సరస్వతీ స్వరూపిణే సహిత శ్రీ హయగ్రీవ పరబ్రహ్మణే నమః. ఆవాహయామి ఆవాహిత దేవతాభ్యో నమః. ధ్యానపూర్వక నమస్కారాన్ని సమర్పయామి. ఓం యస్తే మన్యో వేదద్వజ్రశాయకసహోజ పుష్యతి విశ్వామానశక సహాఖ్యామదా సమార్యన్ త్వయా యుజా సహస్కృతేన సహ సహ సహస్వతా. మన్యురింద్రో మన్యురేవాసా దేవో మన్యుర్హోతా వరుణో జాతవేదాః. మన్యుం విశాయిలతే మానుషేర్యాః పాహినో మన్యో తపాసా సజోషాః. అభేః మన్యో తపసస్తవే యాన్ తపాసా యుజా విజాహి శత్రూన్. అమిత్రః వృత్రః దస్యః చ విశ్వావసోऽన్యాభారాత్వన్నాః. త్వం హి మన్యో అభిభూత్యోజా స్వయంభూర్భామో అభిమాతిషాః. విశ్వదర్శనిస్సహోరిస్సహ వానస్మాన్ సోజప్రతానాసుధేః. అభాగः సన్నపపరేతస్మితవక్రత్వాత్ విజస్య ప్రచేతః. తన్వా మన్యో క్రతుర్జేళాహం స్వాతనోర్బాలదేయాయమేః. అయంతే అస్మ్యుపమేహ్యర్వాంగ్ ప్రాతీచీనः సాహురే విశ్వధాయः. మన్యో వజ్రిన్నభిమామావృత్స్వహనా వదస్యూంగృతబోధ్యాపేః. అభిప్రేహే దక్షిణతో భావా మేధా వృత్రాణి జంఘనా బభూరే. జుహోమి తే ధరుణం మత్తో అగ్రముభాపాం సుప్రాతమాపి భావా. త్వయా మన్యో సరథామా రుజంతో హర్షామానాసో ధృషితా మారుత్వః. మేషావాయుధ సంశిషాన అభిప్రయంతు నరో అగ్నిరూపాః. అగ్నిరేవ మన్యోత్విషితः సాహస్వసేనానేర్నः సహురే హూతయేధి. హత్వాయ శత్రూన్ విభాజస్వ వేద ఓజో విమానో విమృతోనుదస్వ. సహస్వమన్యో అభిమాతిమస్మై రుజన్ భృణన్ ప్రాభృణన్ ప్రేహి శత్రూన్. ఉగ్రంతే పాజో నన్వారో రుద్రేవ శివసో నయస ఏకజత్వో. ఏకో బహో నామాసి మన్యవీళితో విషమో విషం యుధయే సంసీసాధే. ఆకృతరుత్వయా యుజా వయం ద్యుమంతం ఘోషం విజయాయ కృన్మహే. విజేషకృతింద్ర ఇవానవ ప్రభో ఓస్మాకం మన్య అధిపా భావేహ. ప్రియంతే నామా సహురే గృణీమసి విద్వాతముత్సంయత ఆపభూతా. ఆభూత్యాదహజ వజ్రజాయ కసహో బిభర్ష్య బిభూత ఉత్తారం. కృత్వా నో మన్యో సహ మేధ్యేతి మహాధనస్య పురుహూత సంసృతి. సంసృష్టం ధనముభయమో సమాకృతమస్మభ్యం దత్తాం వరుణశ్చ మన్యోః. భయం దధానా హృదయేషు శత్రాపరాజితాసో అపనిలాయంతాం. ధన్వానాజింజాయే మధన్వానా తీవ్రా సముదో జయేమ. ధనశత్రోరపకానం కృణోతి ధన్వానా సర్వాః ప్రదిశో జయేమ. శాంతా పృథివే శాంతా శివమంతరిక్షం ద్యోర్నో విషన్నో అభయన్నో అస్తు. धन्वानागा धन्वाना जिञ्जायेम धन्वाना तीव्राः समुदोजयेम धनुःशत्रोरपकामं गृह्णोति धन्वाना सर्वा प्रदिशो जयेम। आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दण्डि प्रचोदयात्। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः शक्रः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ निरञ्जनाय विद्महे निराभासाय धीमहि श्रीनिवासः प्रचोदयात्। वज्रनखाय विद्महे तीष्ठदग्गष्टाय धीमहि तन्नो नारदघम्म प्रचोदयात्। ॐ भोवराहाय विद्महे हिरण्यगर्भाय धीमहि क्रोडः प्रचोदयात्। मङ्गलं गोसलेन्द्राय महनीय गुणात्मने चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम्। वेद वेदान्त वेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्रान्तरङ्गाय मिथिलानगरीपते भाग्यानां परिपादाय भव्यरूपाय मङ्गलम्। पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलम्। ॐ तद्विष्णो परमं पदगोदरा पश्यन्ति सोरयः देवेव चक्षुराततो तद्विप्रासो विपन्यवो जागृवान् सस्समिल्धते विष्णोर्यत्पारमो पदो पर्याप्यानन्तरायाय सर्वस्तोमोऽतिरात्रमुत्तममहर्भवति सर्वस्याप्ये सर्वस्य दित्ये सर्वमेव तेनाप्नोति सर्वं जयते। ॐ नारायणाय विद्महे वासुदेवाय धीमहि विष्णु प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात्। देवदेवस्य देव्याः अनन्तानन्दभोगोऽस्तु देव्याः अनन्तानन्दभोगोऽस्तु। स्वस्ति मन्त्रार्थाः सत्याः सबलाः सन्ति भवन्तो महान्तो अनुगृह्णन्तो। तथास्तु। यजमानस्य सङ्कल्पित नूतन व्यापार संस्थायां दिनदिनाभिवृद्धिरस्तु। तथास्तु। यजमानस्य सङ्कल्पित निर्मित नूतन चलनचित्रं दिग्विजयता वाप्तिरस्तु। तथास्तु। एतद् निवसित ग्राम सर्वे जनाः सुखिनो भवन्तु। तथास्तु। क्षेमस्थैर्य धैर्य वीर्य विजयाभयायुरारोग्यैश्वर्य धनधान्य गृहपो पुत्रपौत्राभिवृद्धिरस्तु। तथास्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यं पृथिवे सस्यशालिनी देशोऽयं क्षोभरहितो ब्रह्मणाः सन्तु निर्भयाः। कावेरे वर्धतां काले काले वर्षतु वासवः। श्रीरङ्गनाथो जयतु श्रीरङ्गश्रीश्च वर्धता। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ततः महालक्ष्मी ध्यानं समर्पयामि। ॐ लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरे श्रीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मल्लकटाक्षलब्धविभवद्ब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रिया। ध्यानपूर्वक नमस्कारानि समर्पयामि। यथा भागतः कुङ्कुमार्चनाख्यं कर्म करिष्ये इति सङ्कल्प्य। ॐ प्रकृत्यै नमः। ॐ विकृत्यै नमः। ॐ महालक्ष्मी नमः। ॐ महालक्ष्मी नमः। ॐ विकृत्यै नमः। ॐ महालक्ष्मी नमः। ॐ विद्यायै नमः। ॐ महालक्ष्मी नमः। सर्वभूतहितप्रदायै नमः। ॐ महालक्ष्मी नमः। ॐ श्रद्धायै नमः। ॐ महालक्ष्मी नमः। ॐ विभूत्यै नमः। ॐ महालक्ष्मी नमः। ॐ सुरभ्यै नमः। ॐ महालक्ष्मी नमः। ॐ परमात्मिकायै नमः। ॐ महालक्ष्मी नमः। ॐ वाचे नमः। ॐ महालक्ष्मी नमः। ॐ पद्मालयायै नमः। महालक्ष्मी नमः। ॐ सुजये नमः। ॐ महालक्ष्मी नमः। ॐ स्वाहायै नमः। ॐ ओम सुधायै नमः। ओम महालक्ष्मी ओम स्वधायै नमः। ओम महालक्ष्मी ओम धन्यै नमः। ओम महालक्ष्मी नमः। ओम नित्यपुष्टायै नमः। महालक्ष्मी नमः। ओम विभावर्यै नमः। ओम महालक्ष्मी ओम आदित्यै नमः। ओम महालक्ष्मी ओम दित्यै नमः। ओम महालक्ष्मी ओम दीप्तायै नमः। महालक्ष्मी नमः। ओम वसुधायै नमः। ओम महालक्ष्मी ओम वसुधारिण्यै नमः। ओम महालक्ष्मी नमः। ओम कमलायै नमः। ओम महालक्ष्मी ओम कान्तायै नमः। ओम महालक्ष्मी ओम क्षमायै नमः। ओम महालक्ष्मी ओम क्षीरोदसंभवायै नमः। महालक्ष्मी ओम अनुग्रहपरायै नमः। ओम वृद्धये नमः। ओम अनघायै नमः। ओम हरिवल्लभायै नमः। ओम अशोकायै नमः। ओम अमृतायै नमः। ओम लोकशोकविनाशिन्यै नमः। ओम धर्मनिलयायै नमः। ओम करुणायै नमः। ओम लोकमात्रे नमः। ओम पद्मप्रियायै नमः। ओम पद्महस्तायै नमः। ओम क्षमायै नमः। ओम क्षीरोदसंभवायै नमः। ओम अनुग्रहपरायै नमः। ओम वृद्धये नमः। ओम अनघायै नमः। ओम हरिवल्लभायै नमः। ओम अशोकायै नमः। ओम अमृतायै नमः। ओम लोकशोकविनाशिन्यै नमः। ओम धर्मनिलयायै नमः। ओम करुणायै नमः। ओम लोकमात्रे नमः। ओम पद्मप्रियायै नमः। ओम पद्महस्तायै नमः। ओम पद्माक्षे नमः। ओम पद्मसुन्दर्यै नमः। ओम पद्मसुन्दर्यै नमः। ओम पद्माद्भवायै नमः। महालक्ष्मी नमः। ओम पद्ममालाधरायै नमः। महालक्ष्मी ओम देव्यै नमः। महालक्ष्मी ओम मंगलदेव्यै नमः। महालक्ष्मी ओम विष्णुवक्षस्थलस्थितायै नमः। महालक्ष्मी ओम विष्णुपत्न्यै नमः। ओम महालक्ष्मी नमः। ओम प्रसन्नाक्ष्यै नमः। ओम महालक्ष्मी नमः। ओम नारायण समाश्रितायै नमः। महालक्ष्मी नमः। ओम दारिद्र्यध्वंसिन्यै नमः। महालक्ष्मी ओम देव्यै नमः। ओम सर्वोपद्रववारिण्यै नमः। महालक्ष्मी नमः। ओम नवदुर्गायै नमः। महालक्ष्मी ओम महाकाल्यै नमः। महालक्ष्मी नमः। ओम ब्रह्मायै नमः। महालक्ष्मी ओम ब्रह्म विष्णु शिवात्मिकायै नमः। महालक्ष्मी नमः। ओम त्रिकालज्ञान संपन्नायै नमः। महालक्ष्मी नमः। ओम भुवनेश्वर्यै नमः। ओम महालक्ष्मी ओम श्री महालक्ष्म्यै नमः। नाना विविध परिमल पत्र कुंकुमार्चन अंजलिं समर्पयामि। धूपमाघ्रापयामि। ओम मूर्धानं दिवारतिं पृथिव्या वै श्वानरमृताय जातमग्निं कविगौ सम्रातमतिदिञ्जनाना वासन्ना पात्रं जनयन्त देवा। साक्षात् दीपं सन्दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। यथा भागतः अत्रोपस्थितफलोपहार नैवेद्यं समर्पयामि। ओम या फलिनीर्या फला पुष्पायाश्च पुष्पिणेः बृहस्पति प्रचोदयात्स्थानो मुञ्चन्त्वगोहसः। ततः देवस्य त्वासविदुप्रसवे अश्विनोर्बाहुभ्यां पूष्णहस्ताभ्याम् आददे मध्ये मध्ये पानीयं समर्पयामि। उत्तराभूषणं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। ताम्बूलं समर्पयामि। सुवर्णमन्त्रपुष्प दक्षिणानि समर्पयामि। यथा भागतः మంగళ దీపం దర్శయామి. ఒక్కసారి ఎక్కడున్న వైవిఎస్ చౌదరి గారు ఒకసారి రావాలి. उल्लासवल्लविदपालित सप्तलोके निर्वाहगोलकितनेमकटाक्षलीला श्रीरङ्गहर्म्यदलमङ्गलदीपरेखां श्रीरङ्गराजमहिषीं श्रियमाश्रयामः। मङ्गलाशासनपरेर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। मंत्रहीनं क्रियाहीनं भक्तिहीनं हुताशना यत्पुरु तदस्तु ते। शुभाभ्युदयार्थं च शुभे शोभने मङ्गले मुहूर्ते अत्र पृथिव्यायां जम्बूद्वीपे भरतवर्षे अस्य यजमानस्य हस्तं प्रक्षाल्य आचम्य अच्युताय नमः। ओम अनंताय नमः। ओम गोविंदाय नमः। ओम विष्णवे नमः। ओम हस्तं प्रक्षाल्य आचम्य अच्युताय नमः। ओम अनंताय नमः। ओम गोविंदाय नमः। पुनः हस्तं प्रक्षाल्य आचम्य ओम अच्युताय नमः। ओम अनंताय नमः। ओम गोविंदाय नमः। पुनः हस्तं प्रक्षाल्य शुभाभ्युदयार्थं च शुभे शोभने मङ्गले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणे दिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे कृष्णा गोदावर्योर्मध्यदेशे भगवद्भागवताचार्य सन्निधौ अस्मिन् वर्तमान व्यवहारिक चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये स्वस्ति श्री विश्वावसो नाम संवत्सरे अयनद्वय मध्ये उत्तरायणे वसन्त ऋतौ चैत्रम वैशाखमासे शुक्लपक्षे पौर्णम्यां शुभतिथौ वासरावासरस्तु इन्दुवासरे शुभवासरे शुभनक्षत्रे शुभयोग शुभकरणे एवं गुणविशेषण विशिष्टायामस्यां शुभतिथौ अस्य श्री भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य देवदेवस्य जगत्कुडिम्बिनः जगद्रक्षणार्थं लीलयावतीर्णस्य श्रीभूनीला समेत श्री वेङ्कटेश्वर स्वामिनः कृपया सङ्कल्पित अस्य भक्तस्य यजमानस्य गोत्रोद्भवस्य नामधेयस्य रेचर्ल गोत्रोद्भवस्य हरिकृष्ण नामधेयस्य शाश्वत विष्णुलोक नित्यनिवास सिद्ध्यर्थं धर्मपत्नी नाम्नीम लक्ष्मीकुमारी नाम्नीम सह कुटुम्बानां सह बान्धवानां च रेचर्ल गोत्रोद्भवस्य जानकीराम नामधेयस्य शाश्वत विष्णुलोक नित्यनिवास सिद्ध्यर्थं प्रभादेविका नाम्नीम तारक रामाराव साई सौमित्र नामधेयस्य सह कुटुम्बानां सह बान्धवानां च अस्य भक्तस्य यजमानस्य गोत्रोद्भवस्य नामधेयस्य एर्वाकुलगोत्रोद्भवस्य श्रीकान्त नामधेयस्य सुहासिनी नाम्नीं सह कुटुम्बानां सह बान्धवानां च अम्मा చెప్పేటువంటి సంకల్పాన్ని చెప్పండి. మమ అస్మాకం సహ కుటుంబానాం సహ బాంధవానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య ధన ధాన్య పుత్ర పౌత్ర అభివృద్ధి సిద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ఆధ్యాత్మిక ఆదిదైవిక ఆదిభౌతిక తాపత్రయ నివారణ అర్థం మనః అభిలషిత కామన సిద్ధ్యర్థం శ్రీమన్ నారాయణ దివ్య అనుగ్రహ కృపా కటాక్ష ఫల సిద్ధ్యర్థం మమ నూతన వ్యాపార సంస్థాయాం దినదిన అభివృద్ధి సిద్ధ్యర్థం నూతన చలనచిత్ర దిగ్విజయత అవాప్తి అర్థం ప్రారంభ దివసే సమయే ఏ ఏ గ్రహాః అరిష్ట స్థానేషు శుభస్థాన ఫలసిద్ధ్యర్థం అద్య భగవత్ ఆరాధన ఆఖ్యం కర్మ కరిష్యే. हिरण्यगर्भगर्भस्थं हेमबीजं विभावसो अनन्तपुण्यफलदमतः शान्तिं प्रयच्छ मे। हिरण्यगर्भगर्भस्थं हेमबीजं विभावसो अनन्तपुण्यफलदमतः शान्तिं प्रयच्छ मे। ततः यजमानस्य हस्ते पुष्पाक्षराणि निक्षिप्य ध्यानं समर्पयामि। ओम नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदंडाय विघ्नविनाशिने शिवदुदाय श्रीवरदमूर्तये नमो नमः। ओम एकदंताय विद्महे वक्रतुंडाय धीमहि दन्ति प्रचोदयात्। आवाहयामि आवाहित देवताभ्यो नमः। एते अर्घ्यपाद्याचमनीय स्नान वस्त्र गंध यज्ञोपवीता गन्धाक्षत पुष्पधूपदीपोत्तरीयाभरणाद्यलङ्काराः सर्वोपचारान् समर्पयामि। गन्धं समर्पयामि, पुष्पं समर्पयामि, धूपमाघ्रापयामि, दीपं दर्शयामि, धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात्। आवाहयामि आवाहित देवताभ्यो नमः। धूपमाघ्रापयामि। मूर्धानं दिवो हरतिं पृथिव्या वैश्वानरमृताय दहतमग्न्यो कविगो सम्राजमति तिञ्जनानामासन्नापात्रं जनयन्त देवाः। साक्षात् दीपं सन्दर्शयामि। धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि। यथा भागतः अत्रोपस्थित फलोपहार नैवेद्यं समर्पयामि। प्रोक्ष्य परिशिच्य शोषणदाहन प्लावनादिभिर्विशोध्य सुरभिमुद्रयामृते कृत्य ॐ देवस्य त्वा सवितप्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ गणानां त्वा गणपतिं हवामहे कविं गवेनामुपमश्रवस्तव ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नो दविस्सेदसादनो। अनया ध्यानावाहनादिजोडजोपचार पूजयावाहित गणाधिपति देवता सुप्रीताः सुप्रसन्नाः वरदा भवन्तु। जय बोल गणेश महाराज के जय। अनया ध्यानावाहनादि षोडशोपचार पूजया आवाहित महागणाधिपति देवताः सुप्रीताः सुप्रसन्नाः वरदा भवन्तु। उत्तरे शुभकर्मण्य विघ्नमस्त्वित्यनुगृह्णन्तु भवन्तः। उत्तरे शुभकर्मण्य विघ्नमस्तु। ॐ गणानां त्वा गणपतिं हवामहे कविं गवेनामुपमश्रवस्तव ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नो दविस्सीदसादनो। ततः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ निरञ्जनाय विद्महे निराभासाय धीमहि श्रीनिवास प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि विष्णु प्रचोदयात्। ॐ तत्पुरुष विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। आवाहित अत्रोपस्थित देवताः सकल आराधनैः स्वर्चितमस्तु। अथ आवाहनं समर्पयामि। आवाहित देवताभ्यो नमः। ध्यानपूर्वक नमस्कारानि समर्पयामि। सर्वोपचारान् समर्पयामि। ततः ॐ त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यां ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पश्पसे। ॐ आपः पुनन्तु पृथिवीं पृथिवी भूता पुनातु मां पुनन्तु ब्रह्मणस्पतिर्ब्रह्मभूता पुनातु मां। ततः आपः पुनन्तु पृथिवीं पृथिवी भूता पुनातु मां पुनन्तु ब्रह्मणस्पतिर्ब्रह्मभूता पुनातु मां। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ इमं वस्त्राणि वसावसाधे इवोरच्छिद्राहन्तवोः सर्गाः तिरतममृतानि विश्वारथेन मित्रावरुणा सचेते। ॐ यज्ञोपवेदं परमं पवित्रं प्रजापतेर्यः सहजं पुरस्तात्। आयुष्यमग्र्यं प्रतिमञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ततः पुष्पैः पूजयामि। ॐ केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय हरये नमः, श्रीकृष्णाय नमः। ओम वेंकटेशाय नमः। ओम शेषाद्रिनिलयाय नमः। ओम वृषदुग्गोचराय नमः। ओम सदञ्जनगिरीशाय नमः। ओम मेरुपुत्रगिरीशाय नमः। ओम वृषाद्रिपतये नमः। ओम सरस्वामी तटीजुषे नमः। ओम कुमाराकल्पसेव्याय नमः। ओम वज्रदुग्विषयाय नमः। ओम सुवर्चलासैन्यपत्यभराय नमः। ओम सुवर्चलासुतैन्यस्तसैन्यापत्यभराय नमः। ओम रामाय नमः। ओम पद्मनाभाय नमः। ओम सदावायुस्तुताय नमः। ओम त्यक्तवैकुण्ठलोकाय नमः। ओम गिरिकुञ्जविहारिणे नमः। ओम हरिचन्दनगोत्रेन्द्रस्वामिने नमः। ओम शङ्कराजन्यनेत्राब्जविजयाय नमः। ओम वसोपरिजरत्राप्त्रे नमः। ओम अब्धिकन्यापरिष्वक्तवक्षसे नमः। ओम वेङ्कटाय नमः। ओम सनकादिमहायोगिपूजिताय नमः। ओम देवजित्प्रमुखानन्तदैत्यसङ्घप्रणाशिने नमः। ओम शेषद्वीपभसन्मुक्तपूजिताङ्घ्रियुगाय नमः। ओम शेषपर्वतरूपस्थप्रकाशनपराय नमः। ओम तानुस्थापितदार्क्ष्याय नमः। ओम दार्क्ष्याचलवासिने नमः। ओम मायागूढविमानाय नमः। ओम गरुडस्कन्दवासिने नमः। ओम अनन्तशिरसे नमः। ओम अनन्तचरणाय नमः। ओम श्रीशैलनिलयाय नमः। ओम दामोदराय नमः। नानाविध परिमलपत्र पुष्पाञ्जलिं समर्पयामि। धूपमाघ्रापयामि। मूर्धानं दिवाहरतिं पृथिव्यामि ईश्वानरमृताय दातमग्न्यु कविगौ सम्भ्रातमतिरञ्जनाना वासन्नापात्र जनयन्त देवाः। फलिनेरि अधः यजमानस्य हस्ते नारिकेलानि निक्षिप्य नारिकेलं विस्फोटयामि। ओम या फलिनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदास्तानामुञ्चन्त्वगुंवसः। नारिकेलफलोद्भूता त्रिनेत्रहरसम्मदा शिखया दुरितं सर्वं पापं पीडां च मेनुताः। या फलनेर् या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदास्तानो मुञ्चन्त्वगुंवसः। ओम देवस्य त्वादवत प्रथमे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यामाददे। प्रोक्ष्या परिचेत्या शोषणदाहन प्लावनादिविशोध्यासुरभिमुद्रयामृते कृत्यावों देवस्य त्वाच पितुप्रथवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आददे। मध्ये मध्ये पानीयं समर्पयामि। उत्तरापोषणं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। ताम्बूलं समर्पयामि। ओम् अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः श्रियःकाण्डाय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोकसुभ्रूविभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामी पुष्करिणी तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। मङ्गलाशासनपरेर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलम्। जय बोल वेङ्कटेश भगवान् के। अनया ध्यानावाहनादि षोडशोपचार पूजया आवाहित श्री महालक्ष्मी सहित श्री वेंकटेश्वर परब्रह्मणे नमः। सुप्रीतः सुप्रसन्नः वरदा भवन्तु। उत्तरे शुभकर्मण्यविघ्नमस्त्वित्यनुगृह्णन्तु भवन्तः। उत्तरे शुभकर्मण्यविघ्नमस्तु। ॐ तद्विष्णोः परमं पदको सदा पश्यन्ति सूरयः। दिवीव चक्षुराततो तद्विप्रासो विपन्यवो जागृवांसः विष्णोर्यत्परमो पदो पर्याप्यानन्तरायाय सर्वस्तोमोतिरात्रवोत्तममहर्भवति सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जगति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि विष्णु प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात्। ॐ निरञ्जनाय विद्महे निराभासाय धीमहि श्रीनिवास प्रचोदयात्। देवदेवस्य देव्याः अनन्तानन्तभोगोऽस्तु देव्याः अनन्तानन्तभोगो अस्तु। तथास्तु। स्वस्ति मन्त्रार्थाः सत्या सबलाः सन्ति भवन्तो महान्तो अनुगृह्णन्तो स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महीदाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्य पृथिवी सस्यजालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। कावेरी वर्धनां काले काले वर्षतु वासवः। श्रीरङ्गनाथो जगतो श्रीरङ्गश्रीश्च वर्धत। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि। सर्वं श्री कृष्णार्पणमस्तु। అందరూ గమనించవలసిందిగా కోరుతున్నాం. పవిత్రమైనటువంటి ఈ పూజా స్థలంలో అందరూ షూస్ కానీ చెప్పులు కానీ ఏమన్నా ఉంటే ఆ గేటు బయట వదిలి రావాల్సిందిగా కోరుతున్నాము. Crysta, Innova Crysta. 0111 Crysta car కొద్దిగా గేట్కి అడ్డంగా ఉంది, ఎవరిదైనా సరే కొంచెం తీయవలసిందిగా కోరుతున్నాం. 0111 క్రిస్టా కారు. अर्चत प्रार्चत प्रियमेधासो अर्चत अर्चन्तु पुत्रका उदपुरन्न दृष्मर्चत अर्चत प्रार्चत। ॐ या फलिनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रसोदास्तानो मुञ्चन्त्वगोहसः। ॐ या फलिनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदास्तानो मुञ्चन्त्वगोहसः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। पूर्वोच्चरित एवं गुणविच्छेदन विचेष्टायामस्यां शुभतिथौ अस्य श्रीभगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलयावतीर्णस्य अस्य भक्तस्य यजमानस्य गोत्रोद्भवस्य नामधेयस्य चर्लकण्ठि गोत्रोद्भवस्य वेङ्कटेश्वरराव नामधेयस्य धर्मपत्नी पुरन्दरेश्वरी नाम्नीं सह कुटुम्बानां सह बान्धवानां च मम अस्माकं सह कुटुम्बानां सह बान्धवानां च क्षेमस्थैर्यधैर्यवीर्य विजयाभयायुरारोग्य ऐश्वर्यधनधान्य गृहपो पुत्रपौत्राभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधबलपुरुषार्थसिद्ध्यर्थम् आध्यात्मिकादिदैविकादिभौतिकादिदैविक तापत्रयनिवारणार्थं मनः अभिलिखितकामनासिद्ध्यर्थं मम यजमानस्य नूतन सङ्कल्पित चलनचित्र दिग्विजयता प्राप्तिसिद्ध्यर्थं नूतन सङ्कल्पित संस्थायां व्यापार संस्थायां दिनदिनाभिवृद्धिसिद्ध्यर्थम् अद्य प्रारम्भदिवसे ये ये ग्रहाः अरिष्टस्थानेषु शुभस्थान फलसिद्ध्यर्थं भगवद्भागवताचार्य कृपाकटाक्षबलसिद्धिरस्तु। ॐ नारायणाय विद्महे वासुदेवाय धीमहि विष्णुः प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात्। अर्चत प्रार्चत प्रियमेधासो अर्चत अर्चन्तु पुत्रका उदपुरन्न दृष्ट्वर्चत अर्चत प्रार्चत। सुमङ्गलेर्यं मधुरिमागुं समेत पश्यत सौभाग्यमस्य दत्त्वा याधास्तं विपरेतन। అర్చత ప్రార్చ అర్చందుపుత్రగా ఉదపురన్న దృష్మర్చత అర్చత అర్చత ప్రార్చత. యా ఫలినేర్యా ఫలా పుష్పా యాశ్చ పుష్పిణీః బృహస్పతి ప్రచోద స్థానో మంచల్వగోహసః. అర్చత ప్రార్చత ప్రియమేధాసో అర్చతార్చంతు పుత్రగా ఉదపురన్న దృష్మర్చత అర్చత ప్రార్చత. అర్చత ప్రార్చత ప్రియమేధాసో అర్చత అర్చంతపుత్రకావతపూర్ణదృష్ట్వర్చత అర్చత ప్రార్చత యా ఫలినేర్యా ఫలా పుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్థానో ముంచన్త్వగోహసః. ఓం యా ఫలినేర్యా ఫలా పుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్థానో ముంచన్త్వగోహసః. ఓం తద్విష్ణో పరమం పదగో సదా పశ్యంతి సూరయః దివీవ చక్షురాతతం తద్విప్రాసో విమన్యవో జాగృవాంసస్సమేధతే విష్ణోర్యత్పరమం పదం. అర్చత ప్రార్చత ప్రియమేధాసో అర్చతార్చంతుపుత్రకా ఉత పురణ దృష్ట్వర్చత అర్చత ప్రార్చత. ఓం యా ఫలినేర్యా ఫలా పుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్థానో ముంచన్త్వగోహసః. అర్చత ప్రార్చత ప్రియమేధాసో అర్చతార్చంతుపుత్రకా ఉత పురణ దృష్ట్వర్చత అర్చత ప్రార్చత. యా ఫలినీర్యా ఫలా పుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్థానో ముంచన్త్వగోహసః. అర్చత ప్రార్చత ప్రియమేధాసో అర్చతార్చంతుపుత్రకా ఉత పురణ దృష్ట్వర్చత అర్చత ప్రార్చత. యా ఫలినీర్యా ఫలా పుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్థానో ముంచన్త్వగోహసః. యా ఫలినేర్యా ఫలా పుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్థానో ముంచన్త్వగోహసః. ఓం యా ఫలినేర్యా ఫలా పుష్పాయాశ్చ పుష్పిణీః బృహస్పతి ప్రసూతాస్థానో ముంచన్త్వగోహసః. అర్చత ప్రార్చత ప్రియమేధాసో అర్చత అర్చంతుపుత్రకా ఉత పురణ దృష్ట్వర్చత అర్చత ప్రార్చత. అయం ముహూర్త శుభ ముహూర్తో అస్తు. శుభాభ్యుదయార్థం చ శుభే శోభనే మంగళే ముహూర్తే అత్ర పృథివ్యాయాం జంబూద్వీపే భరతవర్షే భరతఖండే శతాబ్దే మేరోర్దక్షిణ దిగ్భాగే శ్రీరంగస్య ఉత్తరదిక్ప్రదేశే గంగా గోదావర్యోర్మధ్యదేశే భగవద్భాగవతాచార్య సన్నిధౌ అస్మిన్ వర్తమాన వ్యవహారేక చాంద్రమానేన ప్రభవాదిష్టి సంవత్సరాణాం మధ్యే స్వస్తి శ్రీ విశ్వావసో నామ సంవత్సరే ఉత్తరాయణే వసంత ఋతౌ వైశాఖమాసే శుక్లపక్షే అద్య పౌర్ణమ్యాం శుభతిథౌ వాసరః వాసరస్తు ఇందువాసరే శుభవాసరే శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయామస్యాం శుభతిథౌ అస్య శ్రీ భగవతో దేవదేవోత్తమస్య శ్రీమదఖిలాండ కోటి బ్రహ్మాండ నాయకస్య దేవదేవస్య జగద్గురుణః జగద్రక్షణార్థం లీలయావతీర్ణస్య శ్రీ భూనీలా సమేత శ్రీ కలియుగ ప్రత్యక్ష దైవ శ్రీ అలరమేల్ మంగా పద్మావతి గోదా సమేత శ్రీ వెంకటేశ్వర స్వామినః కృపయా యజమానస్య సమస్త మంగళావాప్యర్థం సంకల్పిత అస్య భక్తస్య యజమానస్య గోత్రోద్భవస్య నామధేయస్య గోగనుల్ల గోత్రోద్భవస్య గణేశ్వరరావు నామధేయస్య లోకేశ్వరీ నామ్నీం శ్రీనివాస్ నామధేయస్య సహ కుటుంబానాం సహ బాంధవానాం చ పునగనీళ్ళ గోత్రోద్భవస్య చంద్రబాబు నాయుడు నామధేయస్య ధర్మపత్ని భువనేశ్వరీ నామ్నీం లోకేష్ నామధేయస్య ధర్మపత్ని బ్రహ్మణీ నామ్నీం పుత్రస్య దేవాంశ్ నామధేయస్య సహ కుటుంబానాం సహ బాంధవానాం చ రేచర్ల గోత్రోద్భవస్య బాలకృష్ణ నామధేయస్య ధర్మపత్ని వసుధా నామ్నీం వసుంధరా నామ్నీం మోక్షజ్ఞ నామధేయస్య సహ కుటుంబానాం సహ బాంధవానాం చ. చెప్పేటువంటి సంకల్పాన్ని చెప్పండి. మమ మమ అస్మాకం సహ కుటుంబానాం సహ బాంధవానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య ధన ధాన్య పుత్ర పౌత్ర అభివృద్ధి సిద్ధ్యర్థం ఆధ్యాత్మిక ఆదిదైవిక ఆదిభౌతిక తాపత్రయ నివారణ అర్థం మనః అభిలషిత కామనా సిద్ధ్యర్థం శ్రీమన్ నారాయణ దివ్య అనుగ్రహ కృపా కటాక్ష ఫల సిద్ధ్యర్థం మమ నూతన వ్యాపార సంస్థాయాం దినదిన అభివృద్ధి సిద్ధ్యర్థం నూతన సంకల్పిత చలనచిత్ర దిగ్విజయత అవాప్తి అర్థం అద్య ప్రారంభ దివసే ప్రారంభ సమయే ఏ ఏ గ్రహాः అరిష్ట స్థానేషు శుభస్థాన ఫలసిద్ధ్యర్థం భగవత్ భాగవత ఆచార్య కృపా కటాక్ష ఫలసిద్ధ్యర్థం అద్య ఆచార్య శ్రీహస్తేన कारयिष्ये तदादौ वृद्ध्यर्थम् अभ्युदयार्हिरण्यगर्भसमवर्तदाग्रे भूतस्य पतिरेकासीत् सदाचार पृथिवीन्द्यामुदीमां कस्मै देवाय हविषा विधेम। ॐ तद्विष्णोः परमं पदगो सदा पश्यन्ति सूरयः दिवेव चक्षुराततं तद्विप्रासो विपन्यवो जागृवान् सस्समिधते विष्णोर्यत्परमं पदं। ॐ या फलिनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदास्तानो मुञ्चन्त्वगुंवसः तद्विष्णोः परमं पदगो सदा पश्यन्ति सूरयः दिवेव चक्षुराततं तद्विप्रासो विपन्यवो जागृवान् सस्समिधते विष्णोर्यत्परमं पदं। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मीः प्रचोदयात्। ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। महादेव्यै च विद्महे श्रीभूसख्यै च धीमहि तन्नो नीलाः प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। देवदेवस्य देव्याः आनन्दानन्द भोगोऽस्तु देव्याः आनन्दानन्द भोगो अस्तु तथास्तु। దయామృతతరంగిణ్యాం స్తరంగైరివ శీతలైః అపాంగైః సింజతే విశ్వం వెంకటేశాయ మంగళమ శ్రియఃకాంతాయ కళ్యాణ నిధయే నిధయేర్దినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం మంగళాశాసన పరైర్మదాచార్య పురోగమైః సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం. జై బోల్ వెంకటేశ భగవాన్ కే జై. అనయా ధ్యానావాహనాది షోడశోపచార పూజయా ఆవాహిత శ్రీ కలియుగ ప్రత్యక్ష దైవాలర్మేల్ మంగా పద్మావతి గోదా సమేత శ్రీ వెంకటేశ్వర స్వామినే నమః. ధాన్యం ధనం పశం బహుపుత్రలాభం శతసంవత్సరం దీర్ఘమాయుః. ఓం శ్రీం శ్రీమారోగ్యమావేధాక్షోభమానో మహీయతే. ధాన్యం ధనం పశం బహుపుత్రలాభం శతసంవత్సరం దీర్ఘమాయుః. శుభగం శుభం. గొంతు బాగా అయిన తర్వాత బాగా ఎక్కువ తిడతాంలేమ్మా. ఓకే అమ్మ, ఇప్పుడైతే కానీ అయం ముహూర్త శుభముహూర్తో అస్తు. సుముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణామత్యంతానుకూల్యతా ఫలసిద్ధిరస్తు. ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం ధ్రువం ధ్రువేణ హవిషా కస్మై దేవా విబ్రువన్ అయం చ బ్రహ్మణస్పతిః. సుముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణామత్యంతానుకూల్యతా ఫలసిద్ధిరస్తు. తథాస్తు. శుభగం శుభం. ధ్రువంతే రాజా వరుణ ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం భవతి శతాయు పురుషస్యేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతే. రోచనో రోచమాన శోభన శోభమాన కళ్యాణ. ఆ డైలాగ్.